एषः मम स्वामी न। पूर्वं जयशीलः नाम कृषिकः आसीत्। सः लोभी निर्दयः च। तस्य गृहे एका कृष्णधेनुः आसीत्। सा एकं सुन्दरं पुत्रं प्रसूतवती। तदा जयशीलः नितरां सन्तुष्टः, किन्तु सः मातुः क्षीरं पातुं कर्णकाय अवसरं न ददाति स्म। तस्याः समग्रं क्षीरं स्वयं दोग्धी स्म। अल्पे एव काले योग्यस्य आहारस्य अभावतः तरणकः मृतः। जयशीलः धेनुतः अधिकाधिकं क्षीरम् इच्छति स्म, किन्तु धेन्वाः पोषणं न चिन्तयति स्म। एकदा रात्रिः आसन्ना चेदपि धेनुः न प्रत्यागता। कस्यापि धेनुः न दृश्यते चेत् अन्वेषणव्यवस्था करणीया आसीत् ग्रामप्रमुखेन। अतः जयशीलः ग्रामप्रमुखं दृष्ट्वा उक्तवान्, मम धेनुः न दृश्यते इति। ग्रामप्रमुखः जयशीलस्य धेन्वाः अन्वेषणार्थं भटान् प्रेषितवान्। ते सायङ्कालाभ्यन्तरे एकां कृष्णधेनुम् आनीतवन्तः। एषा धेनुः किं भवतः इति अपृच्छत्। ग्रामप्रमुखः एषा न मदीया इति दर्शनमात्रेण अवगतवान् जयशीलः, यतः तदीया धेनुः कृशा आसीत्। एषा तु दृढकाया, पुष्टा, सुन्दरी च आसीत्। एषा मया प्राप्तव्या एव इति विचिन्त्य जयशीलः अवदत्, आम्, एषा मदीया इति। ग्रामप्रमुखस्य अनुमतिं प्राप्य जयशीलः तां स्वगृहं नीतवान्। उत्तमा धेनुः प्राप्ता इति सः नितरां सन्तुष्टः आसीत्। तदीयः एषः सन्तोषः दीर्घकालं न अतिष्ठत्, यतः एषा धेनुः क्षीरं न ददाति स्म। आत्मना अनुष्ठिता मूर्खता तेन अवगता, किन्तु किं वा कर्तुं शक्नुयात् सः। ग्रामप्रमुखस्य पुरतः सः स्वयम् अङ्गीकृतवान् आसीत्, येषां मम धेनुः इति। आत्मना उक्तं निराकर्तुम् अशक्नुवन् सः मौनम् आश्रितवान्। अनन्यगतिकः सः धेनुं गृहे तु स्थापितवान्, किन्तु तस्य योग्यम् आहारं न दत्तवान्। अतः अल्पे एव काले सा क्षीणकाया जाता। वस्तुतः सा धेनुः रणधीरस्य। यस्मिन् दिने जयशीलस्य धेनुः नष्टा, तस्मिन् एव दिने रणधीरस्यापि धेनुः नष्टा। दिनद्वयानन्तरं सः ग्रामप्रमुखं दृष्ट्वा उक्तवान्, मम धेनुः न दृश्यते इति। ग्रामप्रमुखेन प्रेषिताः भटाः सर्वत्र अन्विष्य अन्ते जयशीलस्य कृशां धेनुं प्राप्तवन्तः। तामेव आनीय ग्रामप्रमुखस्य पुरतः उपस्थापितवन्तः च। एषा धेनुः किं भवतः इति रणधीरम् अपृच्छत् ग्रामप्रमुखः। दर्शनमात्रेण एव रणधीरः ज्ञातवान् यत् एषा धेनुः दुर्बलकाया चेदपि दुग्धदात्री इति। योग्यः आहारः दत्तः चेत् एषा अधिकक्षीरं दद्यात् इति निश्चित्य सः ग्रामप्रमुखम् अवदत्, आम्, मम धेनुः एतादृशी एव आसीत् इति। ग्रामप्रमुखः उक्तवान्, एवं तर्हि एतां नयतु भवान् इति। अतः तां गृहं नीत्वा रणधीरः योग्यम् आहारादिकं दत्त्वा प्रीत्या तां पोषितवान्। अल्पे एव काले धेन्वाः आकारः परिवृत्तः। सा पुष्टकाया जाता, अधिकक्षीरं दातुम् अपि उद्युक्ता अभवत् च। नूतनस्य स्वामिनः वात्सल्यपूर्णव्यवहारतः सा सन्तुष्टा आसीत्। कानिचन दिनानि अतीतानि। अत्रान्तरे जयशीलः ज्ञातवान् यत् मम क्षीरदात्री धेनुः रणधीरगृहे अस्ति, स च पुष्टकाया अपि जाता अस्ति इति। अतः सः झटिति रणधीरस्य गृहं गत्वा उक्तवान्, मित्र, प्रमादवशात् भवतः धेनुः मम गृहम् आगता।
मम च धेनुः भवतः गृहे अस्ति, अतः कृपया मम धेनुं प्रत्यर्पयतु इति। एषा धेनुः ग्रामप्रमुखेण मह्यं दत्ता, अतः यत् वक्तव्यमस्ति तत् ग्रामप्रमुखम् एव वदतु इति उक्तवान् रणधीरः। जयशीलः ग्रामप्रमुखं दृष्ट्वा उक्तवान्, आर्य, प्रमादवशात् मम रणधीरस्य च धेनुः परिवर्तिते जाते। प्रवृत्तः दोषः यदा ज्ञातः तदैव अहं भवत्समीपम् आगतः अस्मि। कृपया मम धेनुं प्रतिदापयतु इति। ग्रामप्रमुखः जयशीलम् आहूय अपृच्छत्, जयशीलस्य वचनं किं सत्यम् इति। तदा जयशीलः अवदत्, तेन उच्यमानं सत्यं स्यात् नाम, किन्तु तत्समीपे स्थिता धेनुः दुर्बला अस्थिमात्रकायाच्च जाता अस्ति। अहं तु एतां योग्येन आहारेण पोषयित्वा पुष्टकायां कृतवान् अस्मि। अतः यदि जयशीलः स्वसमीपे स्थितां धेनुं पुष्टकायां कुर्यात्, तर्हि अहं धेनुपरिवर्तनम् अङ्गीकरिष्यामि इति। रणधीरस्य कथनं युक्तमेव इति ग्रामप्रमुखः अवगतवान्। अतः सः जयशीलम् आज्ञापितवान्, मासाभ्यन्तरे भवता एषा धेनुः पुष्टकाया करणीया इति। अनन्यगतिकः जयशीलः गृहं गत्वा स्वगृहे स्थितां धेनुम् उत्तमाहारदानेन सम्यक् पोषितवान्। मासानन्तरं तां ग्रामप्रमुखकार्यालयं प्रति आनीतवान् च। रणधीरः अपि तस्मिन् दिने स्वसमीपे स्थितां धेनुं तत्र आनीतवान्। इदानीं भवान् स्वधेनुं नेतुम् अर्हति इति जयशीलम् उक्तवान् ग्रामप्रमुखः। एतत् श्रुत्वा सन्तुष्टः जयशीलः पुष्टकायां धेनुं नेतुम् अग्रे गतवान्, किन्तु धेनुः तेन सह गमनं निराकृतवती। जयशीलेन पुनरपि प्रयत्नः कृतः, तथापि धेनुः अग्रे पदं न अस्थापयत्। तदा क्रुद्धः जयशीलः हस्तेन बलात् तां प्रहृतवान्। एतस्मात् क्रुद्धः सा क्रोधेन शृङ्गाभ्यां जयशीलं तुम्फितवती। जयशीलः वेदनया क्रन्दनं कृतवान्। तदा ग्रामप्रमुखः निर्णयं श्रावितवान्, जयशील, यद्यपि एषा भवतः स्यात्, तथापि भवतः स्वामित्वं सा न इच्छति इति तु सुस्पष्टम्। भवान् पूर्वं तस्मै योग्यम् आहारं न दत्तवान्, अतः एव सा भवता सह आगमनं निराकृतवती। मासं यावत् भवता इदानीं रणधीरस्य धेन्वाः पोषणं कृतवान्, अतः सा भवता सह आगमनम् अङ्गीकुर्यात्। ताम् एव गृहं नीत्वा योग्येन आहारदानेन पोषयतु। यदि सा पुनः पुत्रं प्रसूयेत, तर्हि भवता क्षीरं प्राप्येत इति। कथा समाप्ता।